ओम यस्य च प्रेतो भूत्वा जहोवादाज्यवन्महं श्रियः पञ्चदशं च श्रीकामः सन्ततं जपेत् आनन्दगर्धमुच्चैवाधिक्रीता इदमिस्तुतां ततयश्रेत्रयः पुत्राः स्वयं श्रीरेव देवतां पद्मासने पद्मपूरो पद्माक्षे पद्मसम्भवे त्वं भावजस्व पद्माक्षेण सौख्यं नमाम्यहम् अस्मधायी च गोदायी धनधायी महादने धनं देदूतां देवी सर्वकामाद्दसिद्धये पुत्रपौत्रतनं धान्यम् अस्विस्वाजाभिगौरधं प्रजानां भवति माताम् आयुष्मन्तं करोति मां चन्द्राभां लक्ष्मीमीशानसूद्यावां श्रियमीश्वरी चन्द्रसूराग्निसर्वाभां श्रीमहालक्ष्मी उपास्महे धनमग्धिर्धनं भाजोदनं सूर्योदनं वसः धनमिन्द्रो बृहस्पतिवरणं धनमस्तुते वैरते यशोभं विपशोभं विपतिपुत्रः शोभं धनस्य शोभिनो मह्यं ददातु शोभिने न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति पदपुण्यानां भक्तानां श्रीसूक्तं जपेच्चदां वर्षन्तु ते विपावृतिमभृश्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्दिशोषिः पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मदलाहिताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्त्वादपद्मं मयि सन्निधत्तो व्यासा पद्मासनस्तां विपुलकटदलपद्मपत्राहिताक्षी गम्भीरावर्धना विस्तनवर्णपितां शुभ्रमस्तोत्थरीयां लक्ष्मीर्दिव्यैर्गजेन्द्रैः मणिगणगजतिष्ठापिता हेमकुम्भैः नित्यं सा पद्महस्तां मम वसतु गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं चीरसमुद्धराजतनयां श्रीरङ्गधामेश्वरी दासीभूतसमस्तदेवमनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मीं सरस्वतीं श्रीलक्ष्मीं वरलक्ष्मीं प्रसन्ना मम सर्वदा पराङ्कुशोपासमपीति पुत्रां करेर्वहन्ति कमलासनस्तां भालार्ककोटिप्रतिभां प्रणेत्रां भजेऽहमम्भां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते श्रीचक्रस्वरूपिणी कामेश्वरी देवता अनुग्रहप्रसादसिद्धिरस्तु सर्वे जना सुखिनो भवन्तु तथास्तु।